मुगेरोषि दुर्गापरमेश्वर्याः क्षेत्रस्य प्राङ्गणे प्रचलिष्यमाण वैदिकनित्यकर्मशिक्षणशिबिरस्य अद्य अन्तिमदिवसः। श्वः जायमान गायत्रीहवनस्य प्राच्याङ्गभूतम् अद्य बालानां द्वारा गायत्रीजपः क्रियमाणः अस्ति। सर्वे बालकाः गायत्री जपमध्ये मग्नाः सन्ति। यो देवः सवितास्माकं धियो धर्माधिगोचरे प्रेरयेत्तस्य तद्भर्गः तद्वरेण्यम् उपास्महे। यः देवः सूर्यनारायणः अस्माकं बुद्धिं प्रचोदयेत् इति मन्त्रस्य अर्थः। गायत्री जपं क्रियमाणाः एते छात्राः पश्यन्तु। अत्र बहु लघु बालकाः अपि सन्ति। केवल सप्तवर्षीयाः अपि एषः बहु लघुबालकः। अद्य छात्राणाम् आचार्यरूपेण श्रीमान् सतीशवर्यः अड्कस्थलः उपस्थितः अस्ति। तेषां मार्गदर्शनानुसारं जपः प्रचलत् अस्ति। श्वः जायमान समारोपसमारम्भस्य पूर्वसिद्धतां कुर्वन्तः एते ब्राह्मणाः श्रीमान् चन्द्रशेखरमहोदयः मोगेरुतः तथा जयराम महोदयः सुಳ್ಯतः, श्रीमान् रमेश महोदयः मधुकुञ्जातः। ಆಗಲೇ ಮಕ್ಕಳೇ, ಈ ಶಿಬಿರದ ಕೊನೆಯ ದಿವಸದ ಸಾಯಂ ಸಂಧ್ಯಾ ವಂದನೆ ಮುಗಿದಿದೆ. ನಿಮ್ಮಿಂದ ಒಳ್ಳೆಯ ರೀತಿಯಲ್ಲಿ ಗಾಯತ್ರಿ ಜಪ ಕೂಡ ಆಗಿದೆ. ಇನ್ನು ನಾಳೆ ಕೊನೆಯ ದಿನ ಸಮಾರೋಪ ಸಮಾರಂಭ. ಈ ಶಿಬಿರ ಎಲ್ಲರಿಗೂ ಖುಷಿ ಕೊಟ್ಟಿದೆಯಾ? ಇನ್ನು ಮುಂದಿನ ವರ್ಷ ಕೂಡ ಬರುವ ವಿಚಾರ ಇದೆಯಾ? ವೆರಿ ಗುಡ್, ವೆರಿ ಗುಡ್. ಆಗಲಿ ಮಕ್ಕಳೇ, ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಆ ಗಾಯತ್ರಿ ಮಾತೆ ಹಾಗೂ ಜಗದಂಬಾ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿ ಮಾತೆ ಒಳ್ಳೆಯದಾಗಲಿ ಎನ್ನುತ್ತಾ ಶುಭಮಸ್ತು ಶುಭಮಸ್ತು ಶುಭಮಸ್ತು.